श्रीपरमात्मने नमः। अथ द्वितीयोऽध्यायः। श्रीभगवानुवाच। अश्वत्थानन्न शोचाश्चं प्राज्ञावादासवाश्च ते गतासु न गतासुश्च नानुशोचन्ति पण्डिताः। न ते बाहञ्जातु नासन्नत्वं मेने जनानिपः। न चैव न भविष्यामः सर्वे वयं तं परं। देहिनोऽस्मि यथा देहे को वरं जवनञ्जरा तथा देहं तरा प्रकृतिरस्वच्छ न मुह्यते। मात्रा स्वस्थ सुखौस्तेत शीतसो सुखदुःखत आगमापायिनो नित्य शान्तिशिक्षा स भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। हरि ओम्। श्रीगुरुभ्यो नमः। हरि ओम्।